अथ एकचत्वारिंशः सर्गः। विसृज्य च महाबाहुर्ऋक्षबानरराक्षसान् भ्रातृभिः सहितो रामः प्रमुमोदासुखं सुखी। अथापराह्नसमये भ्रातृभिः सह राघवः शुश्रावमधुराम्बाणि मन्तरिक्षान्महाप्रभुः। सौम्यरामनिरीक्षस्व सौम्येन वदनेन मां कुबेरभवनात् प्राप्तं विद्धि मां पुष्पकं प्रभो। तव शासनमाज्ञाय गतोऽस्मि भवनं प्रति उपस्थातुं नरश्रेष्ठ स च मां प्रत्यभाषत। निर्जितस्त्वं नरेन्द्रेण राघवेण महात्मना निहत्य युधि दुर्धर्षं रावणं राक्षसेश्वरम्। ममापि परमा प्रीतिर्हते तस्मिन् दुरात्मनि रावणे सगणे चैव सपुत्रे सह बान्धवे। सत्त्वं रामेण लङ्कायां निर्जितः परमात्मना वह सौम्य त्वमेव त्वमहमाज्ञापयामि ते। परमो ह्येष मे कामो यत्त्वं राघवनन्दनं बहिर्लोकस्य संयानं गच्छस्व विगतज्वरः। सोऽहं शासनमाज्ञाय धनदस्य महात्मनः त्वत्सकाशमनुप्राप्तो निर्विशङ्कः प्रतीच्छ माम्। अधृष्यः सर्वभूतानां सर्वेषां धनदाज्ञया चराम्यहं प्रभावेण तवाज्ञां परिपालयन्। एवमुक्तस्तदा रामः पुष्पकेण महाबलः उवाच पुष्पकं दृष्ट्वा विमानं पुनरागतम्। यद्येवं स्वागतं तेस्तु विमानवरपुष्पक आनुकूल्याद्धनेशस्य वृत्तदोषो ननो भवेत्। लाजैश्चैव तथा पुष्पैर्धूपैश्चैव सुगन्धिभिः पूजयित्वा महाबाहु राघवः पुष्पकं तदा। गम्यतामिति चोवाच आगच्छत्वं स्मरे यदा सिद्धानां च गतौ सौम्य मा विषादेन योजय। प्रतिघातश्च ते मा भूत् यथेष्टं गच्छतो दिशः एवमस्त्विति रामेण पूजयित्वा विसर्जितम्। अभिप्रेतां दिशं तस्मात् प्रायात्तत्पुष्पकं तदा एवमन्तर्हिते तस्मिन् पुष्पके सुकृतात्मनि। भरतः प्राञ्जलिर्वाक्य मुवाच रघुनन्दनं विबुधात्मनि दृश्यन्ते त्वयि वीरप्रशासति। अमानुषाणि सत्त्वानि व्याहृतानि मुहुर्मुहुः अनामयश्च मर्त्यानां साग्रो मासो गतो ह्ययम्। जीर्णानामपि सत्त्वानां मृत्युर्नायाति राघव अरोगप्रसवा नार्यो वपुष्मन्तो हि मानवाः। हर्षश्चाभ्यधिको राजन् जनस्य पुरवासिनः काले वर्षति पर्जन्यः पातयन्नमृतं पयः। वाताश्चापि प्रवान्त्येते स्पर्शयुक्ताः सुखाः शिवाः। ईदृशो नश्चिरं राजा भवेदिति नरेश्वरः। कथयन्ति पुरे राजन् पौरजानपदास्तथा एतावाचः सुमधुरा
भरतेन समीरिताः। श्रुत्वा रामो मुदा युक्तो बभूव नृपसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे एकचत्वारिंशत् सर्गः।